रामायणं बालकाण्डं अथ त्रयोदशः सर्गः। पुनः प्राप्ते वसन्ते तु पूर्णः संवत्सरो भवत्। प्रसवार्थं गतो यष्टुं हयमेधेन वीर्यवान्, अभिवाद्य वसिष्ठं च न्यायतः प्रतिपूज्य च अब्रवीत् प्रशितं वाक्यं प्रसवार्थं द्विजोत्तमं। यज्ञो मे क्रियतां ब्रह्मन् यथोक्तं मुनिपुङ्गव, यथा न विघ्नः क्रियन्ते यज्ञांगेषु विधीयतां। भवान् स्निग्धः सुन्मध्यं गुरुश्चोपरमो महान्, वोढव्यो भवता चैव भारो यज्ञस्य चोद्यतः। तथेति च स राजानमब्रवीद् द्विजसत्तमः, करिष्ये सर्वमेवैतद्भवता यत् समर्थितं। ततो ब्रवीद् द्विजान् वृद्धान् यज्ञकर्म सुनिष्ठितान्, स्थापत्ये निष्ठितांश्चैव वृद्धान् परमधार्मिकान्, कर्मांतिकान् शिल्पकारान् वर्धकीन् खनकानपि, गणकान् शिल्पिनश्चैव तथैत नर्तनर्तकान्, तथा शूचीन् शास्त्रविदः पुरुषान् सुब्रहुश्रुतान्। यज्ञकर्म समीहन्तं भवन्तो राजशासनात्, इष्टका बहुसाहस्री शीघ्रमानीयतामिति, उपकार्यः क्रियन्तं च राज्ञो बहुगुणान्वितः। ब्रह्मणावस्थताश्चैव कर्तव्यः सतसः शुभः, भक्ष्यान्नपानैर्बहुभिः समुपेतः सुनिष्ठितः। तथा पौरजनस्यापि कर्तव्याश्च सुविस्तरः, आगतानां सुदूराच्च पार्थिवानां पृथक् पृथक्। वाजीवारणशालश्च तथा सर्यागृहाणि च, भटानां महदावासा वैदेशिका निवासनम्, आवासः बहुभक्ष्यावे सर्वकामैरुपस्थितः। तथा पौरजनस्यापि जनस्य बहुशोभनं, दातव्यमन्नं विधिवत् सत्कृत्य न तु लीलया। सर्वै वर्णा यथा पूजां प्राप्नुवन्ति सुसुत्कृतः, न चावज्ञ प्रयोक्ताभ्य कामक्रोधो वसादपि। यज्ञकर्मसु एव ग्रह पुरुषः शिल्पिनस्ततः, तेषामपि विशेषेण पूजा कार्या यथाक्रमं। येषुः सम्पूजिताः सर्वे वसुभिर्भोजनेन च, यथा सर्वं सुविहितं न किञ्चित् परिहीयते, तथा भवन्तः कुर्वन्तु प्रीतियुक्तेन चेतसा। ततः सर्वे समागम्य वसिष्ठमिदमब्रुवन्, यथेष्टं तत् सुविहितं न किञ्चित् परिहीयते, यथोक्तं तत् करिष्यामो न किञ्चित् परिहास्यते। ततः सुमन्त्रमाहूय वसिष्ठो वाक्यमब्रवीत्, निमन्त्रयश्व निप्रत्रिन् पृथिव्यां ये च धार्मिकः, ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश्चैव सहस्रशः। समानयश्य सत्कृत्य सर्वदेशेषु मानवान्, मिथिलाधिपतिं शूरं जनकं सत्यवादिनां, तमानय महाभागं स्वयमेव सुसुत्कृतं। पूर्वं सम्बन्धिनं ज्ञात्वा ततः पूर्वं ब्रवीमिते, तथा काशीपतिं स्निग्धं सततं प्रियवादिनं, सद्वृत्तं देवसङ्कासं स्वयमेव नयश्वः। तथा कैकय राजानां वृद्धं परमधार्मिकं, श्वशुरं राजसिंहस्य सपुत्रं तमिहानय, अंगेश्वरं महेश्वासं रोमपादं सुसुत्कृतं, वयश्यं राजसिंहस्य सपुत्रं तमिहानय। तथा कोसलराजानां भानुमन्तं सुसुत्कृतं, मगधाधिपतिं शूरं सर्वशास्त्रविशारदं, प्राप्तिज्ञं परमोदारं सत्कृतं पुरुषर्षभं, राज्ञः शासनमादाय चोदयस्य निपर्षभान्, प्राचीनात् सिंधु सौवीरान् सौराष्ट्रेयांश्च पार्थिवान्, दाक्षिणात्या नरेन्द्राश्च समस्तानानयश्वः। सन्ति स्निग्धाश्च ये चान्ये राजानः पृथिवीतले, तानानय यथा क्षिप्रं सानुगान् सह बान्धवान्, एतान् दूतैर्महाभागैरानयश्व निप्राज्ञय। वसिष्ठवाक्यं तच्छ्रुत्वा सुमन्त्रस्त्वरितं तदा, व्याधिसत्पुरुषांस्तत्र राज्ञामानायने शुभान्, स्वयमेव हि धर्मात्मा प्रयातो मुनिशासनात्। सुमन्त्रस्त्वरितो भूत्वा समानेतुं महामतिः, ते च कर्मान्तिकः सर्वे वसिष्ठाय महर्षये, सर्वं निवेदयन्ति स्म यज्ञे यदुपकल्मितं। ततः प्रीतो द्विजश्रेष्ठा
तान सर्वान् मुनिरब्रवीत् अवज्ञया न दातव्यं कस्य चिल्लीलयापि वा अवज्ञया कृतं हन्याद् दातारं नात्र संशयः। ततः कैश्चिदहोरात्रैरुपयातामहीक्षितः बहूनि रत्नान् यादाय राज्ञो दशरथस्य। ततो वसिष्ठः सुप्रीतो राजा नमीदमब्रवीत् उपायाता नरव्याघ्र राजा नस्त्ववशासनात् मयापि सत्कृतः सर्वे यथार्हं राजसत्तम यज्ञियं च कृतं सर्वं पुरुषैः सुसमाहितैः। निर्यातु च भवान् यष्टुं यज्ञायतनमन्तिकात् सर्वकामैरुपहतैर्रूपे तं वै समन्ततः द्रष्टुमर्हसि राजेन्द्र मनसेव विनिर्मितं। तथा वसिष्ठवचनाद् ऋष्यशृङ्गस्य चोभयोः दिवसे शुभनक्षत्रे निर्यातो जगतीपतिः। ततो वसिष्ठप्रमुखः सर्व एव द्विजोत्तमः ऋष्यशृङ्गं पुरस्कृत्य यज्ञकर्मारभंस्तदा। यज्ञवाटं गतः सर्वे यथाशास्त्रं यथाविधि श्रीमांश्च सह पत्नीभिः राजा दीक्षामुपाविशत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रयोदशः सर्गः।